इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः दिव्यानन्द झा। आदौ मुख्य वार्ताः। प्रशासनेन पञ्चस् केन्द्रीय सार्वजनिक क्षेत्रीयोपक्रमेष् निजांशानां विक्रयणम् अनुमोदितम्। देशे उपभोक्तृणां कृते पलाण्डोः उपलब्धतां वर्धयित्ं प्रशासनेन प्रायशः सपादैकलक्ष मीट्रिक टन परिमितस्य पलाण्डोः आयातार्थम् अनुमोदनं विहितम्। केन्द्रीय मन्त्रि परिषदा दिल्ल्याम् अनधिकृत वसतिष् निवसतां चत्वारिंशल्लक्ष प्रायाणां जनानां कृते स्वभूमि स्वामित्व प्रदानाय वैध प्राग्रूपयुतं विधेयकम् अनुमोदितम्। अपि च श्रीलंकायां प्राक्तनः राष्ट्रपतिः नव निर्वाचित राष्ट्रपतेः गोताबाया वर्यस्य भ्राता च महिन्दा राजपक्षे अद्य प्रधानमन्त्रित्वेन शपथं ग्रहीष्यति। वार्ताः विशदीकृत्य। प्रशासनेन पञ्चस् केन्द्रीय सार्वजनिक क्षेत्रीयोपक्रमेष् निजांशानां विक्रयणम् अनुमोदितम्। आर्थिक विषयेण्या मन्त्रिमण्डलीय समित्या भारत शिलोत्पाद पोत परिवहन रेल भारवहन उत्तर पूर्व विद्युदूर्जा टिहरी जल विकास सहयोग सम्बद्धेष् निजीयोद्यमेष् निर्निवेश हेतोः स्वीयानुमोदनम् प्रदत्तम्। एतद्विषयिणीं सूचनां च गतदिवसे उक्त समितेः मन्त्रणोपवेशनाद् अनन्तरं वित्तमन्त्री निर्मला सीतारमणः वार्ताहरेभ्यः प्रकाशितवती। देशीय उपभोक्तृणां कृते पलाण्डोः उपलब्धतां वर्धयितुं प्रशासनेन प्रायशः सपादैकलक्ष मीट्रिक टन परिमितस्य पलाण्डोः आयातार्थम् अनुमोदनं विहितम्। एतदर्थम् उद्घोषणा च एतन्मासस्य षोडशे दिनांके केन्द्रीय खाद्योपभोक्तृ विषय मन्त्रिणा रामविलास पासवानेन विहितासीत्। सम्प्रति ह्यः केन्द्रीय मन्त्रि परिषदा एतत् प्रस्तावः अनुमोदितः। केन्द्रीय मन्त्रि परिषदा दिल्ल्याम् अनधिकृत वसतिष् निवसतां चत्वारिंशल्लक्ष प्रायाणां जनानां कृते स्वभूमि स्वामित्व प्रदानाय वैध प्राग्रूपयुतं विधेयकम् अनुमोदितम्। दिल्ल्यां सम्प्रति एषाम् अनधिकृत वसतीनां स्थायि पञ्जीकरणं सम्भविष्यति। श्रीलंकायां प्राक्तनः राष्ट्रपतिः नव निर्वाचित राष्ट्रपतेः गोताबाया वर्यस्य भ्राता च महिन्दा राजपक्षे अद्य प्रधानमन्त्रित्वेन शपथं ग्रहीष्यति। ध्यानास्पदम् अस्ति यत् शनिवासरे राष्ट्रपति पदाय संजातेषु निर्वाचनेषु स्वीय दलस्य पराजयानन्तरं रानिल विक्रमसिंघे वर्येण प्रधानमन्त्रि पदं परित्यक्तमासीत्। निर्वाचनेषु गोताबाया वर्येण विक्रमसिंघे वर्यस्य दल प्रत्याशी सजित प्रेमदासः पराजितः। लोकसभया ऊनविंशत्यधिक द्विसहस्रतम वर्षीयं लघु निवेश संशोधन विधेयकं ध्वनिमतैः अभ्युपगतम्। विधेयकेऽस्मिन् द्व्यशीत्यधिकोनविंशति शत तमस्य लघु निवेशाधिनियमस्य संशोधनाय प्रस्तावो वर्तते। एतद्विधेयकस्य मुख्यम् उद्देश्यं लघु निवेश क्षेत्रस्य व्यवस्थित विकासः, एतत् क्षेत्र सम्बद्धानां बाधानां दूरीकरणं च वर्तते, येन सारल्येन जनाः वित्तीय साहाय्यं प्राप्नुयुः। आकाशवाण्याः वार्ता सेवा प्रभागेण संस्कृते काश्मीर्यां च अनियत वार्ता प्रवाचक सहानुवादक पदे नियोजनार्थम् आवेदनम् आमन्त्रितमस्ति। आगामिनो डिसेम्बर मासस्य षष्ठो दिनांकः आवेदन प्रेषणाय अन्तिमा तिथिर्विद्यते। इच्छुकाः अभ्यर्थिनः विज्ञप्तेः विस्तृत विवरणार्थं www.newsonair.com इति अन्तर्जाल स्थानके द्रष्टुमर्हन्ति।